दृष्टान्तं समरे चिन्तयासितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य त्रस्तुमभ्यागतो रणम् उपागम्य भविद्राणम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशात्रुविनाशनं जयावाहं जपे नित्यम् आश्रयं परमं शिवं सर्वमाङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्तश्लोकप्रणाशनम् आयुवर्धनमुत्तमं रश्मिनाथं समुद्यान्तं देवसुरनमस्कृतं पूजयस्व विवस्वान्तं भाक्षरं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वीरश्मिभावनः एष एव सुरगणान् लोकन् पथिकवस्तिभिः एष ब्रह्म च विष्णु च शिवस्कन्द प्रजापतिः महेन्द्रो धनदः कालो यामः सौम्यहं पाम्पतिः पितरो वसवः साध्य ह्यविष्णो मरुतो मनुः वायुर्वह्नि प्रजाप्रणः ऋतुकर्त प्रभाकरः आदित्य सवितः सूर्य काकपूषकपस्तिमान् सुवर्णदशोभानु हिरण्यारेतदवाकरः हरिदस्वसहस्राक्षी सप्त सप्तमरीचिमां तिमिरो मन्त शम्भु त्वस्तमार्ताण्डांशु मां हिरण्यगर्भशिशिरस्तापनो भास्करो रविः अग्निगर्भो ददे पुत्र स्कन्दशिशिराशनः व्योमनाथस्तमो भेति जग्युर्जुस्समपारगः घनवृष्टिरिपामित्रो विन्ध्यवीतिप्लवङ्गमः आपति मण्डली मृत्यु पिङ्गलः सर्वतापनः कविर्विश्वमहातेज रक्तसर्वभवोद्भवः नक्षत्राकरताराणाम् अधिपो विश्वभावनः तेजसाम्पि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाद्राये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय ह्रस्वाय नमो नमः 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 नमो नमः सहस्रांशो आदित्याय नमो नमः अम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रपोदाय मार्तण्डाय नमो नमः ब्रह्मेशान अच्युतेशाय सूर्यदित्यवर्चसे भास्वते सर्वभाक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मृतात्मने कृतघ्नाय देवाय ज्योतिसम्पतये नमः तप्तचमीकरावाय वनये विश्वकर्मणे तमोस्तमोऽपि रावये लोकसाक्षिणे नासत्ते स वैभूतं तथैव शृणुति प्रभुः भयते स तपत्ये स भारत्ये स गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठिता एष एव अग्निहोत्रं च फलं चैवाग्निहोत्रिणं वेदश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमाप्तेषु कृत्येषु कान्तरेषु भयेषु च कीर्तयन् पुरुषः कष्टिन्नावसीदति राघव पूजयस्व पूजयस्व नमेकाग्रो देवदेवं जगत्पतिम् एतादृग्नतां जप्त्वा युद्धे सुविजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वमिति अस्यसि एवमुक्त्वा तथागस्यो जगमान च यथा गतम् एतच्छ्रुत्वा महातेजा नस्तक्षोभवातरः धारयांस सुप्रीतो राघवः प्रयतात्मवान् आदित्य प्रेक्षय जप्त्वा तु परं हर्षममाप्तवान् तिचम्य शुचिर्भूत्वा धनुराद्य वीर्यवान् रावणं प्रेक्षयस्तात्मा युद्धाय समुपाग्नमात् सवर्णयात् सर्वयात्न्यनमाहत वदतश्च ततोऽभवत् अतर्वेरवदनरक्षय रामं मुदितमन परमं प्रेष्यमान निशिचरपतिस् अक्षयं विदित्वा स्वर्गमगत्यो वश्यरेति राधे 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 वेंकट।